நமஸ்காரம் ஸ்ரீஹரே நமக ஹரே ராம ஹரே ராம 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 ஹரே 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 கிருஷ்ண ஹரே கிருஷ்ண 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 ஹரே ஹரே இப்பொழுது ஸ்ரீமத் பாகவதத்தை அடிப்படையாக கொண்ட ஸ்ரீமத் நாராயணியத்தில் எண்பத்தி ஒன்பதாவது தசகத்தின் ஸ்லோகங்களை முதலில் மெதுவாக சொல்கிறேன் பின்பு சிறிது வேகமாக சொல்கிறேன் நீங்கள் வீட்டில் இருந்தபடியே பார்த்து பாராயணம் செய்து செய்துகளும் இப்பொழுது முதல் ஸ்லோகம் ததிக கிருத்வாத் அஷமினா प्रशान्तिम् कृत्वैव प्रदिशसि ततः काममखिल प्रशान्ते सुिप्र न खलु भवदीये च्युतिकथा रमा जाने जाने यदि गतव भक्ति तेषु विभवो न सद्यः सम्पद्यः तदिगमदकृत्वा प्रशान्ति कृत्वैव प्रदिशसि ततः कामवकिलम् प्रशान्तेषु क्षिप्रम् न खलु भवदीये च्युतिकथा

स्पष्टं मृकासुर उदाहरणं किलास्मिन् इरवै सद्य प्रसादरुषितान् विधिशङ्करादीन् केचिद् विभो निज गुणानुगुणं भजन्तग भ्रष्टा भवन्ति बत कष्टमदीर्घ दृष्ट्या स्पष्टं वृकासुरमुदाहरणं किलास्मिन् इपुः मूर्वद् श्लोकम् शकुनिजसतु नारदम् एकदा त्वरिततोषमपृच्छदधीश्वरम् சிஷிரீஷம இப்பொழுது இரண்டாவதரவை சக்கு நாரதமே கரிதோஷம் அப்பட்சதீஸ்வர ಸಿದಿದೆಶ ಗಿರೀಶು ಸಾಧುಷು ಇಪ್ಪ ನಾನ್ವದು ಶ್ಲೋಕ ತಪಸ್ತಪ್ ಘೋ ಸಖಲು ಸಪ್ತಮದಿನೇ ಶಿರಶ್ಚಿತ್ त्वा पुरा घर उपस्थाप्य घति क्षुद्रम रौद्रम शिशिकर निधन जगन्नाथ दौरे भवती विमुखा क्वु इरण्डाव तपस्तप्त्वा घोरम् सखलु कुपितः सप्तमदिने शिरश्चित्वा सद्यः पुरहरमुपस्थाप्य पुरतः अतिक्षुद्रं रौद्रम् शिरसि निधनम् जगन्नाथाद्वौरे भवति विमोखानां क्व शुभभक्तिये इप्युद् 5వది శ్లోకం మోక్తారం బంధముక్తో హరిణపతిరివ ప్రాద్రవక్సోథరుద్రం दैत्याद्भीत्यास्मदेवो दिशि दिशि वलते पृष्ठतो दत्तदृष्टिः तूष्णीके सर्वलोके तव पदमधिरोक्ष्यन्तम् उद्वीक्ष्य सर्वम् ूरा देवाग्रतस्त्वं पटुवटु वपुषा वा तस्थिषे दानवाय मोक्तारं बन्धमुक्तो हरिणपतिरिव प्राद्रवत्सोथरुद्रम् दैत्या स्म देवो दिशि दिशि वलते पृष्ठतो दत्तदृष्टिः तूष्णीके सर्वलोके तव पदमधिरोक्ष्यन्तम् उद्वीक्ष्य सर्वम् दूरा देवाग्रतस्त्वम् स्थिषेदानवाय इ आरवद् श्लोकम् भद्रं ते शाकुनेय भ्रमसि किमधुना त्वं पिशाचस्य वाचा सन्देहश्चेन्मधुक्तौ तव किमु न करोषि अङ्गुलीमङ्गमौलौ इत्थं त्वद्वाक्यमूढ शिरसि कृतकर सोपतश्चिन्नपातं भ्रंशो ह्येवं परोपासितु अपि च गतिः शूलिनोऽपि त्वमेव इपु इ दडवै भद्रं तेषाकुनेय भ्रमसि किमधुना त्वं वाचा सन्देहश्चेन्मधुक्तौ तव किमु न इत्थं त्वद्वाक्यमूढ शिरसि कृतकर सोपतश्चिन्नपातं भ्रंशो ह्येवं परोपासितु अपि च गतिः शूलिनोऽपि त्वमेव इपोदे श्लोकं श्लोकम् भृगुं किल सरस्वती निकटवासिनस्तापसात् त्रिमूर्तिषु समादिशन् अधिकसत्वतां वेधितुम् अयं पुनरनादरात् उदितरुद्धरोषे विधौ हरेऽपि च जिगिंसिषौ गिरिजया धृते त्वाम् अगात् इरणा दडवै भृगुं किल सरस्वती निकटवासिन स्तापसात् स्त्रिमूर्तिषु समाधिशन् अधिकसत्वतां वेदितुम् अयं पुनरनादरात् उदितरुद्धरोषे विधौ हरेपि च जिहिंसिषौ गिरिजया धृते त्वामगात् इटाव श्लोकम् सुप्तं रमाङ्कः भुविमङ्पङ्कजलोचनं त्वाम् विप्रे विनिघ्नति पदेन मुदोत्थितस्त्वम् सर्वं क्षमस्व मुनिवर्य भवेत् सदा मे त्वत्पादचिह्नम् इह भूषणम् इत्यवाधीः इरण्डादवे सुप्तं रमाङ्क भुवि विप्रे विनेग््नति पदेन मुदोत्थितस्त्वं सर्वं क्षमस्व मुनिवर्य भवेत् सदा मे त्वत्पाद चिन्हं इह भूषणं इत्यवादी इप्य्ध्व 9th श्लोकं

निश्चित्यते च सुदृढं त्वयि बद्ध सारस्वता मुनिवरादधिरे विमोक्षम् त्वामेवमच्युत पुनश्च्युतिदोषहीनं सत्त्वोचयैकतनुमेव वयं भजामग इपोद श्लोकम् जगत्सृष्ट्यादौ त्वां निगमनिवहैर्वन्दिभिरिव स्तुतं विष्णो सचेत् परमरस निर्द्वैतवपुषम् परात्मानं भूमन् पशुपवनिता भाग्यनिवहम् பரிதாபாந்தியை பவன புறவாசின் பரிபஜே இப்பொழுது இரண்டாவது அடவை ஜகத் சிருஷ்டியாதம் நிகம நிவகை வந்தி பிரிவ ஸ்துதம் விஷ்ணு சச்சேத் பரமரச நிர்வைதவபுஷம் परात्मानं भूमन् पशुपवनिता भाग्यनिभकम् परीता पश्शान्त्यै पवनपुरवासिन् बरिभजे। श्रीहरे नमः हरे राम हरे राम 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 हरे हरे ಹರೇ ಕೃಷ್ಣ ಹರೇ ಕೃಷ್ಣ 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 ಹರೇ ಹರೇ ಇತ್ತು ದಶಕ ಪೂರ್ತಿ ಅಡಿಗೆ ಇಶಕತೆ ಅಡಿಯೋವಿಲ್ಲ ಪೋಕಾ ಸಮೀಕೃಷ್ಣ ನಾರಾಯಣ ನಾರಾಯಣ